ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहरदिवं तौष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते यङ्लुक् प्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र सर्वादौ वयं ञङः ङित्वम् आदाय प्रत्ययलक्षणत्वेन ञङः ङित्वम् आदाय तत्र आत्मनेपदप्रत्ययविधानमेव यङ्लुगन्तात् स्यात् इति एतं पूर्वपक्षं निरासीकुर्वन्तः सिद्धान्तं ज्ञातवन्तः। नाम ग्रन्थकारदृष्ट्या सिद्धान्तद्वारा यथा निरासः कृतः तं पठितवन्तः। तत्र उक्तं यत् विगतपाठे उक्तमासीत् यत् ङित्वस्य प्रत्यय अप्रत्ययसाधारणत्वेन प्रत्ययलक्षण अप्रवृत्तेः यत्र हि प्रत्ययस्य असाधारणं रूपमाश्रीयते तत्रैव तत् राजा इत्यादौ यथा इति व्याख्यायां स्पष्टता प्राप्ता। ततः अतएव सुदृशत्प्रासादः इत्यत्र अत्वसन्तस्य च धातोः इति दीर्घो न, अन्यथा सुदृशात् प्रासादः इति अनिष्टं रूपं भवति स्म इति तत्र पठितम्। अपि च उक्तं ये शीङादयः अनुदात्तङितः तेभ्यः अपि न। कुतः अनुदात्तङितः इति अनुबन्धनिर्देशात्, नाम अस्तिपाशपानुबन्धेन निर्दिष्टं यद्गणेन च इत्यादि तत्र इत्यादिकं पूर्वं यद् ज्ञापितं सङ्कलितम् अभूत् भुवादिप्रकरणे अस्माभिः पठितं तया परिभाषया इदम् अत्र न भवति। नाम अनुबन्धेन निर्दिष्टं कार्यं यङ्लुकि न भवति। तदेव उक्तं तत्र स्तिपाशपा इति निषेधात्। अस्तु, अग्रे पठितम् अत एव शन्नादयो न गणेन निर्देशात् किन्तु शबेव। ततः चर्करीतञ्च इत्यादौ इति अदादौ पाठात् छपो लुक्, नाम शप् आयाति परन्तु तस्य शप् अत्र भवति परन्तु तस्य लुक् भवति अधिप्रभृतिभ्यः शपः। यतोहि यङ्लुगन्तानामपि पाठः अदादिगणे एव मन्यते। वस्तुतः अदादिगणः एव अस्माभिः अधुना पठ्यमानः वर्तते, परन्तु विशिष्य यङ्लुकि प्रक्रियागताः विशेषाः अदादिगणापेक्षया अतिरिक्ताः भवन्ति इति कृत्वा तत्र इदं पृथक्तया प्रकरणं कृतं वर्तते। अस्तु, अपि च सर्वेषां दशगण्यां पठितानां धातूनामपि अपेक्षा अस्ति खलु अत्र। यत्र यत्र यङ् सम्भवति ततः एव खलु यङ्लुक्, अतः अपि पृथक् प्रकरणम्। तदनन्तरम् अस्माभिः सूत्रं पठितं यङो वा इति। यङन्तात् परस्य हलादेः पितः सार्वधातुकस्य इड् वा स्यात् इति सूत्रस्य अर्थः दृष्टः। ईड् वा स्यात्, ईडागमविधायकमिदं सूत्रं। ततः च विशिष्टः सिद्धान्तः पुनः कश्चन पठितः यत् तत्र भूसुवोऽस्ति इति गुणनिषेधः यङ्लुकि भाषायां न। यङ्लुकः प्रयोगः भाषायां यदा क्रियते तदा अयं निषेधः न प्रवर्तते। अतः गुणः भवत्येव, ततः अवादेशोऽपि भवत्येव, बो भूति
बो भवीति बो भूतीति रूपद्वयं गुणयुक्तं लभ्यते एव। ततः नाम अयं सिद्धान्तः कुतः ज्ञाप्यते इति चेत् तत्र उक्तं दाधर्ति दर्धर्ति इत्यादि सूत्रे बो भूतु ते तिक्ते, नाम तत्र बो भूतु इति प्रयोगः कृतः वर्तते, तत्र छन्दसि निपातितं वर्तते, सः प्रयोगः छन्दसि निपातितः वर्तते। ततः उक्तम् अतएव यङ्लुक् भाषायामपि सिद्धः इत्युक्तम्। न च यङ्लुकि अप्राप्ते एव गुणाभावः निपात्यताम् इति वाच्यं प्रकृतिग्रहणे यङ्लुगन्तस्यापि ग्रहणात् इति। प्रकृतिग्रहणे नाम भूसु अस्ति इत्यत्र प्रकृतिग्रहणे यङ्लुगन्तस्यापि ग्रहणं भवति इति परिभाषाद्वारा इदं सिद्धं भवति। अपि च दुष्प्रयोगो दुर्वचनं शाष्ठम् इति, नाम प्रकृतेः दुष्प्रयोगः दुर्वचनम्, अतः प्रकृतिस्तु तत्र मूलरूपेण गृहीतुं शक्या एव इत्यपि विशिष्टः कश्चन सिद्धान्तः अस्माभिः तत्र पठितः। तदनन्तरं बोभवीति इत्यादीनि रूपाणि लटि ईडागमं पुरस्कृत्य, ततश्च लिटि तत्र कृभ्वस्तीनाम् अनुप्रयोगे सति लिटि सर्वाणि अपि रूपाणि अस्माभिः गते पाठे उक्तानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। ननु प्रकृतिग्रहणे यङ्लुगन्तस्यापि ग्रहणम् इत्यत्र किं प्रमाणम् इत्याशङ्क्य न्यायसिद्धम् इदम् इत्याह दुष्प्रयोग इति। षष्ठाध्यायादौ एकाचो द्वे प्रथमस्य इत्यत्र किमिदं दुर्वचनम् एकाचः प्रथमस्य एकस्य स्थाने द्वितयात्मक आदेशः स्थान्यपेक्षया अन्यो विधीयते, उत स्थानिनः एकस्य सतः द्विरुच्चारणं विधीयते, न तु तत्स्थानिनः अतिरिच्यते इति संशय्य दुष्प्रयोगो दुर्वचनम् इति सिद्धान्तितं। तदधिकारस्थत्वात् संज्ञोः इति दुर्वचनमपि तथाविधमेव। ततश्च भू इत्यस्यैव बो भू इति द्विः प्रयुज्यमानतया भूसु अस्ति इति भूग्रहणेन ग्रहणात् यङ्लुक्यपि निषेधसिद्धेः बो भूत्विति निपातनं छन्दस्यैव यङ्लुकि गुणनिषेधः, न तु भाषायामिति नियमलाभः लोकेऽपि यङ्लुक्सिद्धः इति भावः बो भूत इति। अपित्वादीण् ङित्वाच्च न गुणः बो भूवति बो भुवतीति अदभ्यस्तादित्यत् ङित्वात् न भावे ओङिति भावः बो भवीषि बो भोषि बो भूतः बो भूतः बो भूतः बो भूतः बो भवीमि बो भोमि बो भूवः बो भूमः बो भवाञ्चकारेति कास्यने काचित्यां कास्यने काजां वक्तव्यः लिटि इति वार्तिकम् इति एतावान् विशेषः एतावत् पर्यन्तः व्याख्याभागः अपि अस्माभिः गते पाठे पठितः। एतावान् विशेषः अस्माकं क्रमे सम्पन्नः। अधुना तावत् अयम् अस्माकं क्रमे द्वितीयः पाठः यङ्लुक् प्रकरणस्य प्रवृत्तोऽभूत्। अधुना तावत् अस्मत्क्रमे यङ्लुक् प्रकरणस्य अस्य तत्र तृतीयः पाठः आरब्धो भवति। तत्र अधुना तदेव बोभू इति यङ्लुगन्तः यः धातुः तस्य कानिचन रूपाणि केषुचन लकारेषु मूले प्रदत्तानि वर्तन्ते, तानि रूपाणि वयम् अग्रे वदिष्यामः। लुटः बो भविता इति मूलेऽपि रूपं दत्तमस्ति, व्याख्यात्रापि रूपं दत्तमस्ति। रूपाणि वदामः। बो भविता बो भवितारो बो भवितारः बो भवितासि बो भवितास्थः बो भवितास्था बो भवितास्मि बो भवितास्वः बो भवितास्मः।
तदनन्तरं लृटः अपि एकमेकं रूपं तत्र प्रदत्तं वर्तते एव। आम्, तत्र बो भविष्यति इति मूले नास्ति, व्याख्यायामेव दत्तमस्ति। रूपाणि वदामः। बो भविष्यति, बो भविष्यतः, बो भविष्यन्ति, बो भविष्यसि, बो भविष्यत्थः, बो भविष्यतः, बो भविष्यामि, बो भविष्यामः, बो भविष्यामि, बो भविष्यावः, बो भविष्यामः। अत्र क्लेशः एव नास्ति। यथा भूधातोः भविष्यति इति साधितं, तद् बो भू इति धातोः बो भविष्यति इत्यादीनि अत्र साध्यन्ते तावदेव। अतः अत्र यङ्लुगन्तः धातुः सविधे अस्ति चेत् अग्रे तु क्लेशः एव न भवति। अनन्तरं लोटः रूपाणि व्याख्यात्र उक्तानि सन्ति। बो भवीतु, बो भोतु, एवं खलु। एतद् रूपद्वयं प्रथमपुरुषे भवति। कुतः इदम् इति चेत् यङो वा यङन्तात् परस्य हलादेः पितः सार्वधातुकस्य एड् वा स्यात्। सार्वधातुकलकारे तत्र अवश्यमेव अयम् ईडागमः अस्माभिः स्मर्तव्यः। पूर्वं लट् सार्वधातुकलकारः पठितः। लिट् तु आर्धधातुकः, लुडपि आर्धधातुकः, लृडपि आर्धधातुकः। अधुना लोट् सार्वधातुकलकारः अग्रे लब्धः। अतः अत्र तिपि सिपिमिपि च ईडागमविकल्पः। अतः व्याख्यातः कथयति बो भवीतु, बो भवतु नाम ईटः पक्षे यङो वा इत्यनेन ईटः पक्षे बो भवीतु इति, तदभावपक्षे बो भवतु तावदेव गुणो भवति। गुणस्तु बो भवीतु इत्यत्रापि अस्ति, परन्तु तत्र अवादेशः यः अस्ति सः बो भवतु इत्यत्र न भवति तावदेव। एवं खलु इति एकवचने। द्विवचने तातङः पक्षेपि कथयति बो भूतात्, एवं खलु। तातङ्यः वर्तते सः तु न पित् खलु, सः तु ङित् अस्ति। एवं किल। अतः अत्र ईडागमविकल्पः न भवति इत्येव किल वक्तव्यम्। तर्हि बो भवीतु, बो भवतु, बो भूतात् इति लोटि अग्रे अपि सर्वत्र प्रथमपुरुषस्य एकवचने, मध्यमपुरुषस्य एकवचने च त्रीणि रूपाणि अवगन्तव्यानि। द्विवचने बो भूतां, बहुवचने बो भवतु, बो भुवतु, एवं खलु। अदभ्यस्तात् उवञ्च इति अत्रापि स्मर्तव्यं, यथा पूर्वम् आसीत् तद्वदेव। मध्यमपुरुषे एकवचने कथयति हेः अपित्वात् ईणन, एवमेव लोटि मध्यमपुरुषे इदमपि स्मर्तव्यम्। ईडागमः न भवति, यतोहि पितः एव उक्तं खलु, तत् पितः सार्वधातुकस्य इत्युक्तम्। अत्र सार्वधातुकसंज्ञकः सिप् अस्ति, परन्तु तस्य अपित्वं भवति, एवं खलु। तत्र सेर्ह्यपिच्च इत्यनेन, अतः ईट् न भवति, ङित्वान् न गुणः, एवं खलु। नाम ङित्वं कथं, सार्वधातुकमपि अपि सार्वधातुकं ङित्वत् स्यात्, अतः ङित्वं भवति, अतः गुणोऽपि न भवति। अतः बो भूहि इति भवति। अतः बो भूहि, बो भोहि इति न, बो भूहि मध्यमपुरुषे अग्रे अपि अवधानं करिष्यामः। एतादृशः धातुः यदि पुरतः स्यात्, बो भूहि, बो भूतात्,
तातङ्गः पक्षे, द्विवचने बो भूतं, बहुवचने बो भूता इति इमानि रूपाणि भवन्ति। अग्रे कथयति आटः पित्वेन अङित्वात् गुणः, उत्तमपुरुष एकवचने। एवं खलु, आटः पित्वेन, तद् आडुत्तमस्य पिच्चा, तस्य पिदुविधानं क्रियते खलु, तर्हि तस्य प्रयोजनमत्रापि वर्तते। पित्वेन अङित्वात् गुणः, बो भवानी, बो भवाव, बो भवाम। तत्र वस्तुतः आटः पित्वेन इत्युच्यते खलु, प्रकृते मिप् बो भू इत्येतस्मात् मिप् इति प्रत्ययः भवति। तस्य उत्तम इति संज्ञा अपि अस्ति, एवं खलु। अतः अस्य आड् उत्तमस्य पित् च, उत्तमस्य आड् भवति, स च पित् भवति। अतः आटः पित्वेन अङित्वात्, आट् अत्र मिपः खलु विहितः वर्तते। अतः गुणः भवति बो भो आनि, अवादेशः बो भवु आनि। तर्हि प्रकृते यौ वा इत्यस्य प्रवृत्तिः न स्यात् वा? न वा? बो भवानी यङन्तात् परस्य हलादेः पिता, एवमेव सम्यक् सम्यक्। सः पित्त अस्ति चेत् हलादित्वमपि अपेक्षितं खलु। मिप् हलादिः अस्ति, अङ्गीकुर्मः, परन्तु आडागमे सति तु आटः प्रवृत्तिः आदौ भवति। आडागमे सति तु तस्य पित्वम् अस्ति, अस्तु, सार्वधातुकमपि अस्ति, परन्तु हलादित्वं नास्ति, अयं क्लेशः। अतः मध्यमपुरुषे लोटि मध्यमपुरुषस्य एकवचने तत्र गुणः न भविष्यति इति एकः विषयः, अपि च ईड् अपि न भविष्यति इति अपरः विषयः। यत् अपित्वं तत्र सम्पाद्यते, हे यत्र हि अस्ति तत्र। उत्तमपुरुषे अपि हलादिपरकत्वं मिपः न लभ्यते आटः आगमनकारणात्, अतः ईडागमः न भविष्यति इत्यपि अत्र वयं बुद्धौ स्थापयामः, अग्रे प्रयोजनाय भविष्यति यदा वयं रूपाणि वदन्तः गमिष्यामः। बो भवानी, बो भवाव, बो भवाम इति लोटि इमानि रूपाणि सिद्धानि। अग्रे अबो भवीत्, लङ्याः, व्याख्याता कथयति लङ्याः अबो भवीत्, अबो भूत् इति रूपद्वयं भवति। तत्र अबो भवीत् इति ईटः पक्षे रूपम्, अबो भूत् इति ईडभावपक्षे रूपम्। द्विवचने मूले मम पुस्तके किञ्चित् लेखनदोषः जातः वर्तते। तत्र बो अभूताम् इति जातमस्ति, वस्तु अबो भूताम् इति वक्तव्यम्। अबो भवीत्, अबो भूत्, अबो भूताम्, अबो भूताम्, अबो भवुः, बहुवचने किं रूपम्? अबो भवुः। कथयति सिजभ्यस्तविधिभ्यश्च इति जुसि गुणे अवादेशः, झेर्जुस् भवति, उस् इति अवशिष्यते। यतोहि द्वित्वे सति उभे अभ्यस्तम् इत्यनेन अभ्यस्तसंज्ञा भवति खलु बो भू इत्येतस्य। अतः उभे अभ्यस्तम् अभ्यस्तसंज्ञत्वात् सिजभ्यस्तविधिभ्यश्च इत्यनेन जुसः स्थाने, झेः स्थाने जुस् इति आदेशः भवति, उस् इति अवशिष्यते। बो भू उस्, गुणः बो भो उस्, अवादेशः बो भव उस्, बो भवुस्, बो भवुः इति जायते खलु, बो भो उस् इति। अत्र तर्हि बो भू उस् इत्यवस्थायाम् आमां गुणाय एव अवसरः अस्ति, सत्यं। नाम प्रकृते
तत्र गुणनिषेधः न प्रवर्तते वा? झि यः वर्तते सः अपित् सार्वधातुकत्वं भजते खलु? झेः अपित् सार्वधातुकत्वात् सार्वधातुकम् अपित् सार्वधातुकम् इति वत् स्यात्। झि अप् इत्यपि ङिदेव खलु? परन्तु अस्माभिः भवन्ति इत्यादिषु गुणः कृतः अस्ति खलु पूर्वं। भू झि भू अन्ति भो अन्ति भव अ अन्ति भव शप अ अन्ति। प्रकृते तु यः शप आयाति तस्य तु शपः लुक् खलु भवति। अतः प्रकृते लङ्लकारे भू बो भू इत्यस्मात् धातोः झिप् प्रत्ययः शप् आगच्छति तस्य लुक् भवति। झिप् प्रत्यये सति तस्य जुसादेशः क्रियते सत्यं। जुसः उस् इति अवशिष्यते तदपि सत्यं, परन्तु आदेशे कृते सत्यपि अयं यः उस् वर्तते सः उस् किं स्थानिवद्भावेन ङित्त्वं न प्राप्नोति वा? अपित् सार्वधातुकं ङित्वत् स्यात्। झि इति अपित् सार्वधातुकत्वं भजते एव खलु? भवन्ति इत्यादिषु तु शपम् आश्रित्य गुणः प्रवर्तते, प्रकृते तु शपपि नास्ति। एवं खलु? आम्, अधुना मया स्मृतं। वस्तुतः व्याख्यात्र तदुक्तमेव, परन्तु पूर्णतया नोक्तम्, अतः मम स्मरणे नायातं। किमुक्तं पश्यन्तु। सिजभ्यस्तविधिभ्यश्च इति जुसि गुणे अवादेशः। नाम सिजभ्यस्तविधिभ्यश्च इत्यनेन तत्र झेः जुस् आदेशः कृतः। समीचीनं। सिजभ्यस्तविधिभ्यश्च ततः सूत्रं पठितं खलु पूर्वम् अस्माभिः। जसि जुसि च इति सूत्रमस्ति। तेन सूत्रेण अत्र गुणविधानं क्रियते। तत्र झेः ङिति सत्यपि एवं खलु? तस्य स्थाने जातः यः आदेशः जुस् तस्यापि ङित्वे सति जुसि च इति विधानसामर्थ्यात् गुणः भवत्येव। अतः तत्र प्रकृते गुणे अवसरः अस्ति एव, वा न वा? इति अत्र अवधानं कर्तव्यम्। अपि च तत्र लटि प्रथमपुरुषस्य बहुवचने अथवा लोटि वा प्रथमपुरुषस्य बहुवचने अस्माभिः अदभ्यस्तात् इति कृतं। सिजभ्यस्तविधिभ्यश्च एतेन तु किमुच्यते? सिचः अभ्यस्तात् विदेश्च परस्य ङित् सम्बन्धिनः झेर्जुस् स्यात्। सम्यक्। अतः ङिल्लकारेषु झेः जुस् भविष्यति, तदभावे अन्येषु लकारेषु तु तत्र सत्सु निमित्तेषु झस्य अदादेशः भविष्यति इत्यपि अग्रे वयम् अवधानं। एतत् सर्वं पठितमस्ति, परन्तु प्रक्रिया स्मर्तव्या सर्वत्रापि, येन अग्रे भ्रमः न स्यात्। समीचीनम्। अस्तु, अग्रे कथयति। अवोभवीः अवोभोः नाम अवोभवीः इति बोभू सिप्
मध्यमपुरुषस्य एकवचनं खलु? आम्, सत्यं। तत्र सिपः नैव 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 क्षन्तव्यः। लङ्याः अबोभूरित सत्यं सत्यं सम्यगेव। नाम लङि एव मध्यमपुरुषस्य एकवचने उच्यमानमस्ति इदमेतेन। अबोभवीः सिपः सि यः वर्तते तस्य इकारस्य इतश्च इत्यनेन लोपः भवति खलु, ईडागमः च भवति। अबो भू ईस गुणः अबादेशः अबोभव ईस अबोभवीस सस्य ऋत्वविसर्गे सति अबोभवीः इति रूपं सिद्धं भवति। ईडभावपक्षे तु अबोभोः। सम्यक्। द्विवचने अबोभूतं तस्थस्थमिवान्तान्तामः इत्यपि स्मर्तव्यं। बहुवचने अबोभूता, अत्र तु गुणः न भवति। नाम थसि थे च प्रत्यये परतः मध्यमपुरुषस्य द्विवचने बहुवचने च इति भावः। उत्तमपुरुषे कथयति अबोभवम्। अत्रापि अमादेशः भवति खलु, इति कारणात् यङो वा इत्येतस्य प्रवृत्तिः न भवति। कुतः? यतः परतः तत्र हलादिः सार्वधातुकः न लभ्यते। अमादेशानन्तरं तस्य अजादिसार्वधातुकत्वं जायते, अतः ईडागमः अत्र न भवति। लट्लकारे तु तिपि मिपि सिपि सर्वत्रापि भवति, यतोहि हलादिः सार्वधातुकसंज्ञकः परतः लभ्यते इति कारणात्। लोटि एकवचने तु लोटि उत्तमपुरुषस्य एकवचने तु कुतः न भवति? अर्थात् आटः आगमद्वारा तत्र हलादित्वम् एव न लभ्यते। मध्यमपुरुषे बो भूहि इत्यत्र तु तत्र पठितमेव, नाम सेर्स्य पिच्चदस्य अपित्वं भवति, अतः ईडागमः न भवति। एकवचने तु भवति, अतः त्रीणि रूपाणि भवन्ति। बो भवीतु बो भूतु बो भूतात्। एते सर्वेपि अंशाः अग्रे अग्रे अस्माभिः अवधेयाः। तर्हि अबोभवम् इति एकवचने, अबोभूव इति द्विवचने, अबोभूमः इति बहुवचने। नित्यङ्गितः इत्यादिकं पूर्वं यत् पठितं तत्सर्वमपि अत्र अस्माभिः स्मर्तव्यं। सम्यक्। मूले तु अबोभवीत् अबोभूत् अबोभूताम् अबोभवुः ता एवम् एतानि त्रीणि रूपाणि, तत्र ईटः विकल्पसहितानि 4 रूपाणि प्रथमपुरुषस्य लङः उक्तानि वर्तन्ते। अन्यानि अस्माभिः व्याख्यायां दृष्टान्येव, साधितानि च सुष्ठु। ततः अग्रे लकारः भवति, विधिलिङ्लकारः। तस्य कथयति बो भूयात् इति कथयति। विधिलिङि आशीर्लिङि च रूपम् एवं खलु, किं बो भूयात् इति। प्रकृते भवेत् भवेतां भवेयुः इतिवत् बो भवेत् बो भवेतां बो भवेयुः इत्यादीनि रूपाणि न भवन्ति। अदादिगणस्था व्यवस्था अत्र स्मर्तव्या। अद्यात् अद्यास्ताम् अद्युः इत्यादीनि रूपाणि तत्र साधितानि। तत्र तन्नाम प्रथमपुरुषस्य विधिलिङ्गः प्रथमपुरुषस्य एकवचनम्, आशीर्लिङ्गश्च प्रथमपुरुषस्य एकवचनं समानं भवति स्म। भवन्तः स्मरेयुः। अन्यत्र ईषदिषद्भेदः अस्ति। अग्रे अतः तत्रत्या प्रक्रिया स्मर्यते चेत् अत्रापि, नाम अत्र तदेव शपः शप् नास्ति इति कृत्वा भवेत् इतिवत् रूपम् अत्र बो भवेत् इत्यादिकं न सम्भवति। अत्र तु शपः लुक् भवति, चर्करीतञ्च
अदादौ पाठः भवति एतेषाम् अतः अधिप्रभृतिभ्यः शपः इति प्रवर्तते शपेव नास्ति चेत् तदाश्रितानि कार्याणि अपि न भवन्ति अतः विधिलिङि वो भूयात् इत्येव अन्यानि अपि रूपाणि वदामः व्याख्याता कथयति विधिलिङ्गे आशीलिङ्गे च रूपं नाम आशीलिङ्गे अपि समानमेव इदं भवति अग्रे कथयति वो भूयाताम् इति मूले अस्ति खलु वो भूयाताम् कथयति विधिलिङ्गस्तामि रूपं नाम तामि परतः नाम द्विवचने तसि परतः इति वा वक्तुं शक्यते तसः तामादेशः भवति बहुवचने वो भूयुः इति व्याख्यात्रा प्रदत्तं वर्तते रूपाणि अग्रेपि कथयन् अस्ति सर्वाणि रूपाणि वो भूयाः वो भूयातं वो भूयात वो भूयां वो भूयाव वो भूयाम यासुट् न श्रूयते तावदेव एवं खलु नाम विशेषः आशीलिङ्गः लकारापेक्षया इति भावः अग्रे कथयति वो भूयास्तां मूले रूपं दत्तमस्ति खलु कथयति आशीलिङ्गि तामि रूपम् एकवचने तु वो भूयात् इत्येव द्विवचने वो भूयास्तां बहुवचने वो भूयासुः ततः व्याख्यात्र तु वो भूयास्ता इति मध्यमपुरुषस्य बहुवचनम् उक्तं वर्तते मध्यमपुरुषस्य एकवचने वो भूयाः इति विधिलिङ्गः वो भूयाः इति विधिलिङ्गलकारवदेव द्विवचने वो भूयास्तं बहुवचने वो भूयास्ता ततश्च उत्तमपुरुषे वो भूयासं वो भूयास्व वो भूयास्म इति उत्तमपुरुषस्य तु सर्वाणि रूपाणि प्रस्तुतवान् एव ग्रन्थकारः व्याख्यातृग्रन्थकारः अस्तु इति आशीलिङ्गः रूपाणि अपि सम्पन्नानि कथयति लुङस्तिपिसिचि कृते आह वो भू तिप् वो भू च्लि तिप् वो भू सिच् तिप् वो भू सिच् ति इति स्थितिः जाता पठितां लुङः व्यवस्थां स्मारयति गातिस्था इति सिचोलुकु गातिस्थेति गातिस्था गुपाभुभ्यस्य च परस्मैपदेषु इति वयं सुष्ठु पठितवन्तः स्मः एवं खलु ततः अग्रे किं कथयति गातिस्थेति इति व्याख्यायां पूर्णविरामः स्थापयितुं शक्यते यतः अग्रे कश्चन नाम अयं विचारः सम्पन्नः एतत्सम्बद्धः एव एतत्सम्बद्धमेव विचारान्तरं वाक्यान्तरेण उच्यमानमस्ति मूले तत्र इङ्गितं करोति व्याख्याता ईटपक्ष इति मूले उक्तं खलु यमो वा इति ईटपक्षे गुणं बाधित्वा एवं खलु प्रकृते एवं यङो वा इति ईटः अवसरः अस्ति खलु एवम् अस्ति एव यतः यः सिच् आगतः तस्य तु लुक् जातः सिचः आर्धधातुकसंज्ञा अस्ति प्रकृते विहितस्य तिपः तु आर्धधातुकसंज्ञा नास्ति खलु तस्य तु सार्वधातुकत्वम् अस्ति एव कुतः इदमुच्यते चेत् यङो वा इत्येतस्य कृते पित् सार्वधातुकं परतः अपेक्षितं खलु तच्च अस्ति एव अतः लुङि अपि ईट् अत्र स्मर्तव्यः यत्र सिचः लुक् भवति तत्र सिचः अलुकि सति तु परनिमित्तत्वमेव न खलु लभ्यते समीचीनम् अस्तु पश्यामः तत् यथा अग्रे रूपाणि तानि आगमिष्यन्ति तथा तत्र द्रक्ष्यामः कथयति ईटपक्ष इति
मूले पङ्क्तिः आदौ पठनीया। यङो वा इति ईट् पक्षे गुणं बाधित्वा निश्चित्वात् वुक् एवं भुवो वुग्लुङ्लुटोः इति पूर्वं पठितं खलु। तर्हि ईतश्च इतश्चित् इकारलोपे कृते ईडागमे का स्थितिः जाता? अबो भू ईत् कथयति सार्वधातुकार्धधातुक इति गुणं परमविबाधित्वा नित्यत्वात् भुवो वुग्लुङ्लुटोः इति वुक् इत्यर्थः। वुक् पूर्वं पठितः अस्ति अस्माभिः। तर्हि किं भवति? अबो भूवु ईत् अबो भूवीत्। लङि किमासीत्? अबो भवीत्। लुङि किमस्ति? अबो भूवीत् इति व्यत्यासः अस्ति, स्मर्तव्यः। कदाचित् लङं दृष्ट्वा अबो भवीत् इति दृष्ट्वा अरे अत्र तु लुङैव ध्वनिः श्रूयते, अतः अयमपि लुङेव स्यात् इति न, भेदो अस्ति। तत्र भकारात् परतः ऊकारः न श्रूयते, अत्र तु अस्ति। कथयति गुणे कृते अकृते च प्राप्तेः वुको नित्यत्वं बोध्यं। नाम कृताकृतप्रसङ्गी यः विधिः सः नित्यः। तच्च अस्माभिः पूर्वं पठितमेव। एवं खलु अबो भूवीत् इति कथयति उकि कृते सति तेन व्यवधानात् ऊकारस्य न गुणः। उकाव्यवधाने सति तर्हि पुनः सार्वधातुकार्धधातुकयोः इत्यनेन तु गुणः अशक्यः। एवं खलु द्विवचने नैव ईटः अभावपक्षे अबोभूत्, अत्र तु गुणः भवत्येव सिचिलुकि सति। एवं खलु लुङि इदं समानम् आसीत्, क्षन्तव्यं लङि लुङि च इदं समानम् अस्ति। तत्र अबोभूत् इत्यासीत् प्रकृते, अपि ईडभावपक्षे अबोभूत् इत्येव अस्ति, नास्ति रूपे भेदः। सम्यक्। ततश्च द्विवचने अबोभूताम् इदमपि समानमस्ति, यथा लङि तद्वदत्रापि। एवं खलु बहुवचने कश्चन विशेषः उच्यमानः वर्तते। लङि अबो भवुः इति आसीत् किल, अत्र तु अबो भूवुः इति भविष्यति। तत्र विशेषः स्मार्यमाणः अस्ति। कथयति ननु लुङः झेर्जुसि वुकि अबो भूवुः इति रूपं वक्ष्यति। तदयुक्तं नाम तन्न युज्यते। कुतः? कथयति आतः इति सूत्रे सिज्लुकि आदन्तादेव झेर्जुसि। एवं खलु आदन्तादेव झेः जुस् भवति, सिज् लुकि सति प्रकृते सिज् लुक् जातः वर्तते खलु। आदन्तादेव झेर्जुसि नियमनात् इत्यतः एतत् सर्वं पूर्वं पठितमस्ति अस्माभिः भ्वादौ। कथयति इत्यत आह अभ्यस्ताश्रयो जुसि इति मूले पश्यन्तु। अभ्यस्ताश्रयो जुस् कथयति सिजभ्यस्तविधिभ्यश्च इत्यनेन अभ्यस्तात् परत्वात् जुसित्यर्थः। सिजभ्यस्तविधिभ्यश्च इति सूत्रे सिचः परत्वम् आश्रित्य यः जुस् प्राप्तः तस्यैव अयं नियमः, न तु अभ्यस्ताश्रयजुसः इति भावः। अभ्यस्तसंज्ञा च बोभू इत्येतस्य अस्ति एव। एवं खलु कथयति अबोभू उस् इति स्थिते जुसि च इति गुणमाशङ्क्याः नित्यत्वाद् वुगिति। नित्यत्वाद् वुक् जुसि च इति गुणापेक्षया इत्यर्थः। अतः लुङि इदमपि स्मर्तव्यम्। अबोभूवु उस् अबोभूवुस् सस्यरूपत्वे विसर्गति अबोभूवुः अग्रे कथयति व्याख्याता अबोभूवुरिति कथयति न च अत्र अभ्यस्ताश्रयजुसं बाधित्वा
परत्वात् अदभ्यस्तात् इति अदादेशः स्यात् इति शङ्क्यम्। अभ्यस्ताश्रयजुसः अदादेशापवादत्वादिति भावः। सः अपवादः भवति। अपवादः परापेक्षया अपि बलीयान् भवति खलु। एवं किल इति प्रथमपुरुषस्य रूपाणि लुङि दृष्टानि। अग्रे अबोभूवीः इति मध्यमपुरुषे ईटः पक्षे एवं खलु। अत्रापि उक् तत्सर्वं भवति खलु। अभावे न तदभावपक्षे अबोभोः एवं खलु। इदं लङि अपि समानं, तत्रापि एवमेव। ईटः पक्षे तत्र अबोभवीः इति आसीत्, परन्तु ईडभावपक्षे अबोभोः इति। द्विवचने अबोभूतं, बहुवचने अबोभूता एवं किल इति मध्यमपुरुषः। उत्तमपुरुषस्य रूपाणि अपि कथयति व्याख्याता अबोभूवम्। अत्र ईडागमः न भवति, यतोहि हलादिः सार्वधातुकत्वं परतः नास्ति। द्विवचने अबोभूव, बहुवचने अबोभूम इति इमानि अत्र रूपाणि भवन्ति। अग्रे मूले व्याख्याता इङ्गितं करोति मूलं प्रति इत्यादीति। मूले उक्तं खलु अभीभविष्यद् इत्यादि। एवं खलु। तत्र लृटि अस्माभिः बो भविष्यति एवं खलु। बो भविष्यत्, बो भविष्यतः, बो भविष्यन्ति इत्यादीनि रूपाणि साधितानि खलु। प्रकृते लृङि तत्र इतश्च इति भवति तावदेव। खलु तत्र अबी भविष्यत् इति न स्यात्। मूले अबो भविष्यत् इति भवेत्। तत्र प्रायः किञ्चित् लेखने तत्र ओकारः ईकारवदे दृश्यते, तथा नास्ति। तत्र ओकारमेव कुर्मः सम्यक्। अतः अबो भविष्यत्, अबो भविष्यताम्, अबो भविष्यन्। व्याख्याता कथयति अबो भविष्यताम्, अबो भविष्यन् इत्यादि व्यक्तम्। अबो भविष्यत्, अबो भविष्यताम्, अबो भविष्यन्, अबो भविष्यः, अबो भविष्यतम्, अबो भविष्यत, अबो भविष्यम्, अबो भविष्याव, अबो भविष्याम इति इमानि रूपाणि अत्र भवन्ति। तर्हि सम्यक्तया भूधातोः सर्वां प्रक्रियां यङ्लुकि स्मरामः। यद्यपि अग्रे प्रक्रियायां भेदाः भविष्यन्ति, यतः यङ्लुवन्तः सर्वोऽपि धातुः ऊकारान्तः एव लप्स्यते इति तु नास्ति खलु। अन्येपि धातवः सन्ति, तेभ्यः विशिष्टा व्यवस्था द्रष्टव्या अस्ति। अधुना स्पर्धधातुं स्वीकृतवान्। आत्मनेपदी धातुः भवति। प्रकृते तु सर्वं यङ्लुवन्तस्तु सर्वोऽपि परस्मैपदी एव। अतः तत्र स्पर्धधातोः पास्पर्धीति इति रूपं कथयति। व्याख्याता कथयति स्पर्धधातोः यङ्लुकि द्वित्वे स्पर्ध षट्पूर्वाः खयः इति पकारशेषे पस्पर्ध दीर्घोकितः इति दीर्घे पास्पर्ध इत्यस्मात् लटस्थिपि शपि गुणे शपोलुकि ञो वा इति ईडागमे रूपं पास्पर्धीति। ईडभावे त्वाः पास्पर्धीति। पास्पर्धति इति स्थिते झषस्तथोर्धोधः पास्पर्धद्धि इति तकारस्य धकारः
पास्पर्धधि इति स्थितिः उक्ता एव खलु, अग्रे कथयति झलाञ्झषि इति पूर्वधकारस्य दकारः इति भावः। पास्पर्धधि पास्पर्धि इति प्रथमपुरुषस्य एकवचने रूपम् अस्ति। तत्र प्रथमपुरुषस्य द्विवचने पास्पर्धः इति रूपं दत्तं, बहुवचने पास्पर्धति। अदभ्यस्तात् इत्यनेन झेः अदादेशो भवति इति भावः। सम्यक्। मध्यमपुरुषस्य एकवचने तत्र पास्पर्त्सि पास्पर्धसि इति भवति। धकारस्य जष्ट्वेन दकारः, तस्य धकारस्य चर्त्वेन तकारः, साक्षात् तावदेव। पास्पर्त्सि पास्पर्त्सि एवं खलु। द्विवचने नैव, पास्पर्त्सि इति मध्यमपुरुषस्य एकवचने जातं खलु। अत्र किम् ईडागमः न स्यात् वा? वा न वा? न स्यात्, स्याद् यदि तर्हि प्रायः अविशेषेण नोक्तं स्यात्, अस्ति चेत् तर्हि रूपं किं स्यात् इति जिज्ञासा खलु जायते। तत्र मध्यमपुरुषे तावत् नाम अस्माकं भूधातोः लट्लकारे अपि तत्र बो भवीति बो भवति बो भूतः, बहुवचने बो भवति इति रूपं साधितम्। ततः लटि बो भवीषि बो भोषि इति रूपद्वयं तदपि भवति खलु। यद्यपि मूले न दत्तं, परन्तु तदस्माभिः अवगन्तव्यम्। व्याख्यात्रा तु दत्तं बो भवीषि बो भोषि। तद्वत् प्रकृते अपि पास्पर्ध ई सि षत्वं भविष्यति। पास्पर्धीषि पक्षे पास्पर्त्सि इति रूपं, नाम ईडभावपक्षे पास्पर्त्सि इति रूपद्वयम् अत्रापि सम्भवेदेव खलु इति अहं चिन्तयामि। कश्चन निषेधः तादृशः मया तु नावगम्यमानः अस्ति अत्र। समीचीनम्। अग्रे पास्पर्त्सि इति मूले अस्ति। तदनन्तरम् अग्रे द्विवचने पास्पर्धा पास्पर्धः पास्पर्धा एवं वा? नैव, पास्पर्धः इत्येव वा? सत्यं, तथोर्धोधः, झषस्तथोर्धोधः। अतः मध्यमपुरुषस्य बहुवचने अपि पास्पर्धः इत्येव रूपं, द्विवचने अपि पास्पर्धः इत्येव रूपं, बहुवचने अपि पास्पर्धा इत्येव समानं रूपं। यतो झषस्तथोर्धोधः, तथोः अत्र थकारस्यापि धकारः भविष्यत्येव। सम्यक्। उत्तमपुरुषे व्याख्याता कथति मिव्वस्मस्सु पास्पर्धीमि पास्पर्ध्मि। नाम ईटः पक्षे पास्पर्धीमि, ईडभावपक्षे पास्पर्ध्मि, द्विवचने पास्पर्ध्वः, बहुवचने च पास्पर्ध्मः, एवं रूपाणि भवन्ति। अग्रे लिट् भवति। तत्र लिटि आमन्तात् क्रियः अनुप्रयोगे सति एकं रूपं व्याख्यात्रा प्रदत्तं वर्तते। पास्पर्धाञ्चकार रूपाणि वदामः।
पास्पर्धाञ्चकार पास्पर्धाञ्चक्रतुः पास्पर्धाञ्चक्रुः पास्पर्धाञ्चकर्थ पास्पर्धाञ्चकृतुः पास्पर्धाञ्चक्र पास्पर्धाञ्चक्र पास्पर्धाञ्चकृप पास्पर्धान् उत्तमपुरुषस्य एकवचने पास्पर्धाञ्चकार पास्पर्धाञ्चकर पास्पर्धाञ्चकृप पास्पर्धाञ्चकृम। ततः भुविलिटि पास्पर्धां बभूव पास्पर्धां बभूवतुः पास्पर्धां बभूवुः पास्पर्धां बभूविथ पास्पर्धां बभूवतुः पास्पर्धां बभूव पास्पर्धां बभूव पास्पर्धां बभूविव पास्पर्धां बभूविम। असिलिटि पास्पर्धामास पास्पर्धामासतुः पास्पर्धामासुः पास्पर्धामासिथ पास्पर्धामासतुः पास्पर्धामास पास्पर्धामास पास्पर्धामासिव पास्पर्धामासिम। लुटि पास्पर्धिता पास्पर्धितारौ पास्पर्धितारः पास्पर्धितासि पास्पर्धितास्थः पास्पर्धितास्थ पास्पर्धितास्मि पास्पर्धितास्वः पास्पर्धितास्मः। लृटि पास्पर्धिष्यति तद् व्याख्यात्र पास्पर्धितादि लुटः एकं रूपं दत्तमस्ति। लृटः पास्पर्धिष्यति इति एकं रूपं दत्तमस्ति। पास्पर्धिष्यति पास्पर्धिष्यतः पास्पर्धिष्यन्ति पास्पर्धिष्यसि पास्पर्धिष्यत्थः पास्पर्धिष्यथ पास्पर्धिष्यामि पास्पर्धिष्यावः पास्पर्धिष्यामः। इमानि रूपाणि भवन्ति। लोटि व्याख्याता कथयति प्रथमपुरुषस्य रूपाणि पास्पर्धीतु पास्पर्धु पास्पर्धीतु ईडः पक्षे ईडभावपक्षे पास्पर्धु द्विवचने पास्पर्धात् बहुवचने पास्पर्धतु खलु अदभ्यस्तात्। मध्यमपुरुषे तु मूले यः विशेषः उक्तः वर्तते तं विशेषं पुरस्कृत्य कथयन्नस्ति। हेः अपित्वात् ईडभावं सिद्धवत्कृत्याः हुजल्भ्यो इति मूले उक्तं खलु हुजल्भ्यो हेर्थिः खलु। झलन्तात् परतः हि अस्ति अतः तस्य स्थाने धित्वं भवति। अतः पास्पर्धि एवं खलु। तत्र यङन्तः धातुः पास्पर्ध इति भवति खलु। पास्पर्धद्धि इत्यवस्थायाम् अत्र पूर्वधकारस्य झरोझरिसवर्ण इत्यनेन लोपः तदेव कथयन्नस्ति। पास्पर्धीति नैव हेर्धिभावे तत्र आदौ किम् उक्तवान् सिद्धवत्कृत्याः हुजल्भ्य इति मूले उक्तं खलु हुजल्भ्य हेर्धि पास्पर्धि इति। ततः कथयति पास्पर्धीति अर्थात् पास्पर्धि इति मूले उक्तमस्ति इति भावः। अस्तु अग्रे हेर्धिभावे झरोझरिसवर्णे इति वाद्धलोपः विकल्पेन धलोपः भवति पूर्वधकारस्य। यस्मिन् पक्षे धलोपो न भवति तत्र तु धकारस्य पूर्वधकारस्य जष्ट्वेन दकारे सति पास्पर्धि इति धकार द्विधकार युक्तं रूपम् अत्रापि भवति। तत्र पूर्वधकारः दत्वं प्राप्नोति इति एतावान् व्यत्यासः। एवं खलु। तत्र द्विवचने पास्पर्धं बहुवचने नैव पास्पर्धि इति एकवचने सिद्धं पास्पर्धि एतद् मध्यमपुरुषस्य एकवचने खलु पास्पर्धि पास्पर्धि इति रूपद्वयं। द्विवचने पास्पर्धं बहुवचने पास्पर्धा अपि च लोटि वयं स्मः इत्यपि स्मर्तव्यम्। लोटोलङ्घवति इति न्यायेन तस्थस्थमिवान्तान्तं तामः इत्यत्र तदपि अत्र भवति परन्तु चषस्ततोर्धोधः इत्यनेन धकारे सति पास्पर्धं पास्पर्धा पूर्वधकारस्य विकल्पेन लोपः झरोझरिसवर्णे इत्यनेन एवं खलु। पक्षे तु
तत्र एकधकारयुक्तं रूपमपि श्रूयते, पक्षे द्विधकारयुक्तं रूपम् अत्रापि श्रूयेत एव। एवं खलु उत्तमपुरुषे पास्पर्धानि, आडुत्तमस्य पिच् इत्यादिकं सर्वं भविष्यति खलु। पास्पर्धानि, द्विवचने पास्पर्धा वा बहुवचने पास्पर्धाम इति इमानि रूपाणि भवन्ति। सम्यक्। अग्रे लङ्लकारः भवति। तत्र कथयति व्याख्यातः लङिति, लङ् इति उदाहरणसूचनं, नाम लङि उदाहरणानि अधुना अग्रे उच्यन्ते इति भावः। कथयति ईटि अपास्पर्धीत् इति सिद्धवत्कृत्या ईडभावपक्षे आह। एवं खलु ईटः पक्षे अपास्पर्धीत् इति, एवं खलु। तदभावपक्षे तु तत्र उच्यमानः अस्ति विशेषः अपास्पर्त् अपास्पर्ध इति रूपद्वयं। कथं कथयति अपास्पर्धत् अर्थात् ति तिप इति प्रत्ययः भवति, तत्र ति इत्येतस्य इकारस्य लोपो भवति। अपास्पर्धत् इति स्थिते हल्ङ्यादिनातकारलोपे, एवं खलु तकारस्य लोपो भवति। पास्पर्ध इत्येव अवशिष्यते। वावसाने इति चर्त्वविकल्प इति भावः, अतः एव अपास्पर्त् अपास्पर्ध इति रूपद्वयं लभ्यते। द्विवचने कथयति अपास्पर्धां, बहुवचने अपास्पर्धुः इति। अग्रे कथयति सिपि तु अपास्पर्ध स् इति स्थिते ज्यष्ट्वे दश्च इति दकारस्य ऋत्वपक्षे अपास्पर ऋस्, एवं खलु तत्र अपास्पर्ध इति स्थिते कथयति जष्ट्व्यां, जष्ट्वात् झलाञ्जश् झषि इत्यनेन धकारस्य स्थाने दकारः गच्छति खलु। अपास्पर्धस् तदनन्तरं दश्च इति सूत्रं यत् पठितं तेन दकारस्य ऋत्वं र इति अवशिष्यते। अपास्पर्स् कथयति इति स्थिते हल्ङ्यादिना सकारलोपः किमवशिष्यते अपास्पर रोरि इति रेफलोपे ढ्रलोपे पूर्वस्य दीर्घोणः इति दीर्घे विसर्गे अपास्पाः इति रूपम्। त्वम अपास्पाः, त्वमपास्पाः, मध्यमपुरुषः खलु। एवं खलु कथयति न च दीर्घे दश्च इति ऋत्वम् असिद्धमिति शङ्क्यम्। ढ्रलोपे पूर्वस्य दीर्घोणः इति सूत्रे ढ्रग्रहणेन लणसूत्रे जरघृधेः अजर्घाः इति भाष्यप्रयोगेण च पूर्वत्रासिद्धम् इत्यस्य अप्रवृत्तिबोधनात् इति स्पष्टमेव उक्तम्। उपायः स्पष्ट एव उक्तः भाष्यप्रामाण्यं पुरस्कृत्य। तर्हि लङि तत्र परन्तु सम्यगेव सम्यक् अस्माभिः लङः रूपाणि तु उक्तानि, लृटः अपि उक्तानि, लोटः किम् उक्तानि वा? आम् उक्तानि अस्तु। आम् इदानीं लङि प्रथमपुरुषस्य इमानि रूपाणि उक्तान्यभूवन्, अन्यानि अपि वक्तव्यानि खलु। मध्यमपुरुषे तर्हि रूपाणि कथं? मध्यमपुरुषस्यापि उक्तानि सत्यम्। उत्तमपुरुषस्य अवशिष्यन्ते। तत्र कथयति अपास्पर्धम् अपास्पर्ध्व अपास्पर्ध्म इति। सम्यक् इति लङः रूपाणि सिद्धानि। विधिलिङि कः विशेषः? तं विशेषम् अग्रे व्याख्याता कथयिष्यति। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं
तोष्टुयमानोऽप्यगुणो विभुः विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च यङ्लुक् प्रकरणस्य अस्माकं क्रमे अयं तृतीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।